ओम श्री परमात्मने नमः। गीताभ्यासे 5-20 न प्रहृष्येत प्रियं प्राप्य, a study by S.L. Abhyankar. The shloka is न प्रहृष्येत प्रियं प्राप्य नो द्विजेत प्राप्य च प्रियं स्थिरबुद्धिरसम्मूढो ब्रह्मविद् ब्रह्मणि स्थितः. पदच्छेदे न प्रहृष्येत प्रियं प्राप्य न उद्विजेत प्राप्य च अप्रियं स्थिरबुद्धिः असम्मूढः ब्रह्मविद् ब्रह्मणि स्थितः. वाक्यांशशः विश्लेषण. We have the columns here. अनुक्रमाङ्काः, अव्ययानि, अन्ये सुबन्ताः, कर्तृपदीयाः, कर्मपदीयाः, विधेयभावे कृदन्तं तिङन्तं. जनः प्रियं प्राप्य न प्रहृष्येत, अप्रियं प्राप्य न उद्विजेत च ब्रह्मणि ब्रह्मविद् स्थिरबुद्धिः असम्मूढः स्थितः भवति. अन्वयार्थः. जनः प्रियं प्राप्य न प्रहृष्येत, अप्रियं प्राप्य न उद्विजेत च. One must not become excitedly happy on getting something likable, nor should feel dejected on getting something unlikable. स्थिरबुद्धिः असम्मूढः ब्रह्मविद् ब्रह्मणि स्थितः भवति. One with steadfast intellect, free of all perturbances, knowledgeable of Brahma, attains Brahma. प्रहृष्येत. प्रहृष् धातोः विधिलिङ्ग् लकारे प्रथमपुरुषः एकवचनं. प्रहृष् चतुर्थगणीयः परस्मैपदी. टू बी ग्लैड, टू रिजॉइस. प्राप्य प्र प्लस आप, प्राप धातोः ल्यबन्तं. प्राप पंचमगणीयः परस्मैपदी. टू गेट, ऑब्टेन, गेन, एक्वायर. उद्विजेत. उत् प्लस विज धातोः विधिलिङ्ग् लकारे प्रथमपुरुषः एकवचनं. उद्विज षष्ठगणीयः आत्मनेपदी. परस्मैपदी इन एपिक literature. To be grieved or afflicted, to be agitated. अप्रियम. न प्रियम इति अप्रियम, न तत्पुरुषः. प्रिय एडजेक्टिव. प्रीणाति प्रितर्पणे क. कंपैरेटिव डिग्री प्रेयस. सुपरलेटिव डिग्री प्रेष्ठ. डियर, बिलवेड, लाइक्ड, वेलकम, फेवरेट. बंधु प्रियाम. दिस इज फ्रॉम कुमार संभव. प्रकृत्यैव प्रिया सीता रामस्यासीन महात्मनः. प्लीजिंग, एग्रीएबल, लाइक दैट. स्थिर बुद्धि. स्थिर बुद्धि विशेषणम्. अत्र पुल्लिंगं प्रथमैकवचनं. स्थिरा बुद्धिः यस्य सः स्थिर बुद्धिः. बहुव्रीहि. स्थिर एडजेक्टिव. स्था किरच, स्टेडफास्ट. असम्मूढ़ः. न सम्मूढ़ः इति असम्मूढ़ः, न तत्पुरुषः. सम्मूढ़ और सम्मूढ़ रिटर्न विथ अनुस्वारः और विथ द्वित्व ऑफ म. स्टूपिफाइड, अनकॉन्शियस, सेंसलेस, infatuated, foolish. ब्रह्मविद. ब्रह्म वेत्ति इति ब्रह्मविद विशेषण. अत्र पुल्लिंगम प्रथमा एकवचनम. दिस इज उपपद तत्पुरुष. ब्रह्म, ब्रह्मन् नपुंसकलिंगम प्रथमैकवचनम. ब्रह्मन् नॉइटर. ब्रूह्मनिन्. नकारस्य अकारे क्रतो ऋतो सत्यम, ऋतो रत्वम. This is from Unadi Sutra. The Supreme Being, regarded as impersonal and divested of all quality and action. According to the Vedantins, Brahman is both the efficient and the material cause of the visible universe, the all-pervading soul and spirit of the universe, the essence from which
all created things are produced and into which they are absorbed. Asti tavan nitya shuddha buddha mukta swabhavam sarvajnam sarvashakti samanvitam brahma. ब्रह्मणि ब्रह्मन् नपुंसकलिंगम सप्तम्यैक वचनम स्थितः स्था धातोः क्त विशेषणं स्थित अत्र पुल्लिंगम प्रथमा एकवचनम. छंदो विश्लेषण. न प्रहृष्येत् प्रियं प्राप्य अष्टाक्षराणि. प्रियं प्राप् एतेषां मात्राः एका द्वे द्वे. नो द्विजेत् प्राप्य च प्रियम् अष्टाक्षराणि. प्यचाप्रि एतेषां मात्राः एका द्वे एका. स्थिरबुद्धिरसम्मूढो अष्टाक्षराणि. रसम्भू एतेषां मात्राः एका द्वे द्वे. ब्रह्मविद् ब्रह्मणि स्थितः अष्टाक्षराणि. मणिस्थि एतेषां मात्राः एका द्वे एका. पंचमाध्यायस्य 20तमे 5-20 श्लोके अनुष्टुप् छन्दः. स्वाध्याय notes of self-study. The anvayarthaah are straightforward. There is no deeper meaning to be elaborated. Janah priyam prapya na prahushet, apriyam prapya na udvijecchya. One must not become excitedly happy on getting something likable, nor should feel dejected on getting something unlikable. स्थिर बुद्धि असम्मूढ़ ब्रह्मविद् ब्रह्मणि स्थितः भवति. One with steadfast intellect, free all perturbances, knowledgeable of Brahma, attains Brahma. न प्रहृष्येत् प्रियं प्राप्य नो द्विजेत् प्राप्य च प्रियम is rather an explanation of how to practice equanimity, samyam, in day-to-day life. The phrase Brahmani Sthita was there in the previous shloka also and was mentioned as a logical corollary that equanimity, samyam, would lead to attaining final beatitude, being Brahmani Sthita, victory over birth and death, Sarge Jaya. Shubhamastu.